चंद्रमः आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणामाय आपामायतनम् आयतनवान् भवति ये यत्र नक्षत्रायमायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति ओ मायानाय व्यवस्थितवन्तो यदाय अप मायाय ऐनाय स्वयं आयतनवान् भवति स्वामा आयतनं वेद आयतनवान् भवति माया आयतनं वेद आयतनवान् भवति एवं वेद एको आयतनं वेद आयतनवान् भवति संवत्सरो आपामायतनम् आयतनवान् भवति संवत्सरमात आयतनं वेद आयतनवान् भवति वैश्य संवत्सरादिमायतनं यदा मानवति यतनम् ओ ज्ञाना पुष्पा नामा पृष्ठानि वेद तच्चे पृष्ठिकिन्तं दृष्टेयमहुं काराकिरम्